तेषां कश्चन अभिप्रायः भवति तद्ज्ञापनाय ते तत्र पृच्छन्ति। इदानीम् अयं खलु कार्यक्रमः प्रचलिष्यति। तत्र प्रथमतया अस्माकं मध्ये प्रतिभागी वर्तते हर्षमिश्रः। तमहम् आकारयामि। वादतोषित विश्वेशं धर्ममार्गप्रवर्तकं वन्दे श्रीहरिहरानन्दं कर्पात्रं जगद्गुरुं। श्रीगुरुभ्यो नमः। अस्यां समायोजितायां सभायां तत्र सिद्धान्तकौमुद्यां संज्ञाप्रकरणे मुखनासिका वचनोनुनासिकः इति सूत्रमस्ति। अतः तं विषयमादाय कश्चन विचारः प्रस्तूयते। मुखनासिका वचनोनुनासिकः सूत्रमिदं द्विपदात्मकं। मुखनासिका वचनः इति प्रथमान्तम्, अनुनासिकः इत्यपि प्रथमान्तं पदम्। अत्र च सूत्रार्थः भवति मुखसहितनासिकयोच्चार्यमाणो वर्णो अनुनासिकसंज्ञः स्यात् इति सूत्रार्थः। एवञ्च अत्र मुखनासिका वचनोनुनासिकः इत्यत्र मुखनासिका वचनः इत्यत्र समासविषये कश्चन विवादः वर्तते। कुतः? यतोहि अत्र सिद्धान्तकौमुदीरीत्या मुखेन सहिता मुखसहिता चासौ नासिका चेति मुखनासिका, मुखनासिकया वचनः मुखनासिका वचनः उच्यते असौ इति वचनः इति तु कर्मव्युत्पत्तिः। तत्पक्षे कर्तृकरणे कृता बहुलम् इति सूत्रेण मुखनासिका इति तृतीयान्तस्य पदस्य वचन इति कृदन्तेन सह समासो भवति। एतावता अयमर्थः तत्र भट्टोजीदीक्षितः प्रस्तुतः। अयमेव अर्थश्च श्रीमता नागेशेनापि शेखरे प्रस्फुटीकृतः वर्तते। परन्तु भाष्ये तावत् मुखेन नाम उच्यते अनेन, नाम उच्चारणजन्यज्ञानविषयीक्रियते अनेन इति वचनं मुखम्, अर्थात मुखेन सहिता मुखसहिता चासौ नासिका च इति मुखनासिका वचनम् अस्य असौ मुखनासिका वचनः इति करणव्युत्पत्तिः बहुव्रीहि समासश्च दर्शितः। अतः भाष्यानुसारेणस्तु मुखनासिका वचनोनुनासिकः इति सूत्रस्थ भट्टोजीदीक्षितः